सिन्दूरारुणविग्रहां त्रिनयनां माणिक्यमौळीस्फुरत् तारानायकशेखरां स्मितमुखीम् आपीनवक्षोरुहां पाणिभ्याम् अळिपूर्णरत्नचषकं रक्तोत्पलं बिभ्रतीं सौम्यां रत्नघटस्थरक्तचरणां ध्यायेत् परामम्बिकाम् अरुणां करुणातरङ्गिताक्षीं धृतपाशाङ्कुशपुष्पबाणचापाम् अणिमादिभिरावृतां मयूखैः अहमित्येव विभावये भवानीं ध्याये पद्मासनस्थां विकसितवदनां पद्मपत्रायताक्षीं हेमाभां पीतवस्त्रां करकलितलसद्येम पद्मां वराङ्गीं सर्वालङ्कारयुक्तां सततमभयतां भक्तनभ्रां भवानीं श्रीविद्याशान्तमूर्तिं सकलसुरनुतां सर्वसम्पत्प्रदात्रीं सकुङ्कुमविलेपना अळिकचुम्बिकस्तूरिकां समन्दहसितेक्षणां शशरचापपाशाङ्कुशाम् अशेषजनमोहिनीम् अरुणमाल्यभूषां परां जपाकुसुमभासुरां जपविधौ स्मरेत् अम्बिकाम्। श्रीमाता श्रीमहाराज्ञी श्रीमत्सिंहासनेश्वरी चिदग्निकुण्डसम्भूता देवकार्यसमुद्यता उद्यद्भानुसहस्राभ चतुर्बाहुसमन्विता रागस्वरूपपाशाद्य क्रोधकराकुशोज्ज्वलान् मनोरूपेषु कोदण्ड पञ्चतन्मातृसायका निजारुणा प्रभापूर मज्जद्ब्रह्माण्डमण्डलां चम्पकाशोकपुन्नाग सौगन्धिकलसत्कचा कुरुविन्द्रह्मनिश्रेणी कनट्कोटीरमण्डिता अष्टमी चन्द्रविभ्राज दलिकस्थलशोभिता मुखचन्द्रकलङ्काभ मृगनभिविशेषकां वदनस्मरमाङ्गल्य गृहतोरणचिल्लिकां वक्रलक्ष्मी परिवाह चलन्मीनावलोचना नवचम्पक पुष्पाभा नासादण्डविराजिता ताराकान्तितिरस्कारी नासभरणवासुरा कादम्बमञ्जरी क्लुप्ता कर्णपूरमनोहरा ताटङ्कयुगलीभूता तप्पनोडुपमण्डला पद्मरागशिलादर्शा परिभाविकपोलभूः नवविद्रुमबिम्बश्रीन्ययकारिदनच्छदा शुद्धविद्यन्पुराकार द्विजपङ्क्तिद्वयोज्ज्वला कर्पूरविटिकामोदा समाकर्षी दिगन्तरा। निजसल्लापमाधुर्य विनिद्भत्सितकच्छपी मदास्मितप्रभापूर मज्जत्कामेशमानसा अनाकलितसादृश्य चिबुकर्षि विराजिता कामेशबद्धमाङ्गाल्य सूत्रशोभितगन्धरा कनकागाधकेयूर कमनीय भुजान्विता रत्नग्रैवेय चिन्ताकलोलमुक्ताफलान्विता कामेश्वर प्रेमरत्नमणिप्रतिपनस्तनि नाभ्यालवालरोमाली लताफल कुचद्वयी लक्ष्यरोमलताधार तासामुन्नेय मध्यमा स्तनाभरदलान्मध्य पटबन्धवलित्रया अरुणारुणकौसुम्भ वस्त्रभास्वत्कटितटी रत्नकिङ्किणि रम्या राष्ट्रनाधामभूषिता कामेशज्ञातसौभाग्य माधवोरुद्वयान्विता माणिक्यमकुटाकार जनुद्वया विराजिता इन्द्रगोपपरिक्षिप्त स्मरतूनाभजन्दिका गूढगुल्पकुर्मपृष्ठ जयिष्णुप्रपदान्विता नकदीतिथि संजन्न नमोजनतमोगुणा प्रदद्वय प्रभाजाल पराकृत सरोरुहा सिंजानमणिमञ्जीर मण्डितश्रीपदाम्बुजा माराली मन्दगमना महालावण्यशेवधिः सर्वारुणानवद्याङ्गी सर्वाभरणभूषिता। शिवकामेश्वरार्कस्था शिवा स्वाधीनवल्लभा सुमेरुशृङ्गमध्यस्था श्रीमन्नगरनायिका चिन्तामणिगृहान्तस्था पञ्चब्रह्मासनस्थिता महापद्माटवी संस्था कदम्बवनवासिनी सुधासागरमध्यस्था कामाक्षी कामदायिनी देवश्रीगणसङ्गाता स्तूयमानात्मवैभवा भण्डासुरवधोद्युक्ता शक्तिसेनसमन्विता सम्पत्करी समारूढा सिन्दूरव्रजसेविता अश्वारूढाधिष्ठिता स्वा कोटिकोटिभिरावृता चक्रराजरथारूढा सर्वायुद्धपरिष्कृता गेयचक्ररथारूढा मन्त्रिणी परिसेविता किरिचक्ररथारूढा दण्डनादा पुरस्कृता ज्वालामालिनिका क्षिप्ता वह्निप्राकारमध्यगा बण्डसैन्यवधोद्युक्ता शक्तिविक्रमहर्षिता नित्या पराक्रमाटोपा निरीक्षणसमुत्सुका बण्डपुत्रवधोद्युक्ता बाला विक्रमनन्दिता मन्त्रिण्यन्वा विरचिता विषङ्गपदतोषिता विशुक्रप्राणहरणा वाराही वीर्यनन्दिता कामेश्वरमुखालोका कल्पितश्रीगणेश्वरा। महागणेश निर्भिन्न विघ्नयन्त्र प्रहर्षिता भण्डासुरेन्द्र निर्मुक्त शस्त्र प्रत्यस्त्र वर्षिणी कराङ्गुलिनखोत्पन्न नारायण दशाकृतिः महापाशुपतस्त्राङ्गी निर्दग्धासुरसैनिका कामेश्वरास्त्र निर्दग्धा सबण्डासुरशून्यका ब्रह्मोपेन्द्र महेन्द्रादि देव संस्तुत वैभवा हरनेत्राग्निसन्धग्धा कामसञ्जीवन औषधिः श्रीमद्वाग्भवकूटैकस्वरूपमुखपङ्कजा कण्ठादकटिपर्यन्त मध्यकूटस्वरूपिणी शक्तिकूटैकतापन्न कट्यधोभागधारिणी मूलमन्त्रात्मिका मूलाकूटत्रयकळेबरा कुलामृतैकरसिका कुलसङ्केतपालिनी कुलाङ्गना कुलान्तस्था कौलिनी कुलयोगिनी अकुला समयान्तस्था समयाचारतत्परा मूलाधारैकनिलया ब्रह्मग्रन्थिविभेदिनी मणिपूरान्तरुडिता विष्णुग्रन्थिविभेदिनी आज्ञाचक्रान्तरालस्था रुद्रग्रन्थिविभेदिनी सहस्राराम्बुजारूढा सुधासाराभिवर्षिणी तटिल्लता समरुचि षट्चक्रोपरि संस्थिता महाशक्तिकुण्डलिनी भिसतन्तूतनीयसी। भवानी भावना गम्या भवारण्यकुटारिका भद्रप्रिया भद्रमूर्तिर्भक्तसौभाग्यदायिनी भक्तिप्रिया भक्तिगम्या भक्तिवश्या भयापहा शाम्भवी शारदाराध्या शर्वाणी शर्मदायिनी शाङ्करी श्रीहरी साध्वी शरच्चन्द्रडिबानना शातोदरी शान्तिमदी निराधारा निरञ्जना निर्लेपा निर्मला नित्या निराकारा निराकुला निर्गुणा निष्कला शान्ता निष्कामा निरुपप्लवा नित्यमुक्ता निर्विकारा निष्प्रपञ्चा निराश्रया नित्यशुद्धा नित्यबुद्ध्या निरवध्या निरन्तरा निष्कारणा निष्कलङ्का निरुपाधिर्निरीश्वरा नीरागारागमदनी निर्मदा मदनाशिनी निश्चिन्ता निरहङ्कारा निर्मोहा मोहनाशिनी निर्ममा ममता हन्त्री निष्पापा पापनाशिनी निष्क्रोधा क्रोधशमनी निर्लोभा लोभनाशिनी निःसंशया संशयज्ञी निर्भवा भवनाशिनी निर्विकल्पा निराबाधा निर्भेदा भेदनाशिनी निर्नाशा मृत्युमदनी निष्क्रिया निष्परिग्रहा निष्तुला नीलचिकुरा निरापाया निरत्यया दुर्लभा दुर्गमा दुर्गा दुःखहन्त्री सुखप्रदा। दुष्टदूरा दुराचार शमनी दोषवर्जिता सर्वज्ञा सान्द्रकरुणा समानाधिकवर्जिता सर्वशक्तिमयी सर्वमङ्गला सद्गतिप्रदा सर्वेश्वरी सर्वमयी सर्वमन्त्रस्वरूपिणी सर्वयन्त्रात्मिका सर्वतन्त्ररूपमनोन्मणि माहेश्वरी महादेवी महालक्ष्मी मृडप्रिया महारूपा महापूज्या महापातकनाशिनी। महामाया महासत्त्वा महाशक्तिर्महारथिः। महाभोगा महेश्वर्या महावीर्या महाबला। महाबुद्धिर्महासिद्धिर्महायोगेश्वरेश्वरी। महातन्त्रा महामन्त्रा महायन्त्रा महासना। महायागक्रमाराध्या महाभैरवपूजिता। महेश्वर महाकल्प महाताण्डव साक्षिणी। महाकामेश महिषी महात्रिपुरसुन्दरी। चतुष्षष्ट्युपचाराढ्या चतुष्षष्टिकलामयी। महाचतुष्षष्टिकोटि योगिनी गणसेविता। मनुविद्या चन्द्रविद्या चन्द्रमण्डलमध्यगा। चारुरूपा चारुहासा चारुचन्द्रकलाधरा। चराचर जगन्नाथा चक्रराजनिकेतना। पार्वती पद्मनयना पद्मरागसमप्रभा। पञ्चप्रेतासनासीना पञ्चब्रह्मस्वरूपिणी। चिन्मयी परमानन्दा विज्ञानगणरूपिणी। ध्यानध्यातृ ध्येयरूपा धर्मा धर्मविवर्जिता। विश्वरूपा जागरिणी स्वपन्ती तैजसात्मिका। सुप्ता प्राज्ञात्मिका तूर्या सर्वावस्था विवर्जिता। सृष्टिकर्त्री ब्रह्मरूपा गोप्त्री गोविन्दरूपिणी। संहारिणी रुद्ररूपा तिरोधानकरीश्वरी। सदाशिवा अनुग्रहदा पञ्चकृत्या परायणा। भानुमण्डलमध्यस्था भैरवी भगमालिनी। पद्मासना भगवती पद्मनाभ सहोदरी। उन्मेष निमिषोत्पन्न विपन्न भुवनावली। सहस्रश्रीशवदना सहस्राक्षी सहस्रपात्। आब्रह्मकीटजननी वर्णाश्रमविदायिनी। निजाज्ञारूपनिगमा पुण्या पुण्यफलप्रदा। श्रुतिसीमन्दसिन्दूरी कृतपादाब्जधूलिका। सकलागमसन्दोहा शुक्तिसम्पुटमौक्तिका। पुरुषार्थप्रदा पूर्णा भोगिनी भुवनेश्वरी। अम्बिका नादिनिधना हरिब्रह्मेन्द्रसेविता। नारायणी नादरूपा नामरूपा विवर्जिता। ह्रींकारी ह्रीमती हृद्या हेयोपादेयवर्जिता। राजा राजर्चिता राज्ञी रम्या राजीवलोचना। रञ्जनी रमणीरस्या रणत्किङ्किणिमेखला। रमा राकेन्दुवदना रतिरूपा रतिप्रिया। रक्षाकरी राक्षसग्नी रामा रमणलम्पटा। काम्या कामकलारूपा कदम्ब कुसुमप्रिया। कल्याणी जगदक्कन्दा करुणारससागरा। कलावती कलालापा कान्ता कादम्बरिप्रिया। वरदा वामनयना वारुणी मदविह्वला। विश्वादिका वेदवेद्या विन्ध्याचलनिवासिनी। विधात्री वेदजननी विष्णुमायाविलासिनी। क्षेत्रस्वरूप क्षेत्रेशी क्षेत्रक्षेत्रज्ञपालिनी। क्षयवृद्धि विनिर्मुक्ता क्षेत्रपालसमर्चिता। विजया विमला वन्द्या वन्दारूजनवत्सला। वाग्वादिनी वामकेशी वह्नि मण्डलवासिनी। भक्तिमत्कल्पलतिका पशुपाशा विमोचिनी। संवृता शेषपाषण्डा सदाचारप्रवर्तिका। तापत्रयाग्निसन्तप्ता समाह्लादनचन्द्रिका। तारुणी तापसाराध्या तनुमध्या तमोपहा। चितिस्तत्पदलक्ष्यार्था चिदेकरसरूपिणी। स्वात्मानन्दलवीभूता ब्रह्मध्यानन्दसन्ततिः। परा प्रत्यक्षितिरूपा पश्यन्ती परदेवता। मध्यमा वैखरी रूपा भक्तमानसहंसिका। कामेश्वर प्राणनाडी कृतज्ञा कामपूजिता। शृङ्गाररससम्पूर्णा जया जालन्धरस्थिता। ओड्यानपीठनिलया बिन्दुमण्डलवासिनी। रहोयागक्रमाराध्या रहस्त तर्पणतर्पिता सद्यः प्रसादिनी विश्वा साक्षिणी साक्षिवर्जिता षडङ्गदेवता युक्ता षाड्गुण्यपरिपूरिता नित्यक्लिन्ना निरुपमा निर्वाणसुखदायिनी नित्यषोडशिकारूपा श्रीकण्ठार्थशरीरिणी प्रभावती प्रभारूपा प्रसिद्धा परमेश्वरी मूलप्रकृतिरव्यक्ता व्यक्ता व्यक्तस्वरूपिणी व्यापिनी विविधाकारा विद्या विद्यस्वरूपिणी महाकामेशनयना कुमुदह्लालकौमुदी भक्तः दत्तमो भेद भानुमद्भानुसन्ततिः शिवदूती शिवाराध्या शिवमूर्तिः शिवङ्करी शिवप्रिया शिवपरा शिष्टेष्टा शिष्टपूजिता अप्रमेया स्वप्रकाशा मनोवाचा मगोचरा चिच्छक्तिश्चेतनारूपा जडशक्तिर्जडात्मिका गायत्री व्याहृत्री सन्ध्या द्विजवृन्दानिषेविता तत्त्वासना तत्त्वमयी पञ्चकोशान्तरस्थिता निस्सीममहिमा नित्ययौवना मतशालिनी मदगूर्णितरक्ताक्षी मदपाटलगण्डभूः चन्दनद्रवदिग्धाङ्गी चाम्पेयकुसुमप्रिया कुशला कोमलाकारा कुरुकुल्ला कुलेश्वरी कुलकुण्ठालया कौलमार्गतत्परसेविता कुमारगणनादाम्बा दुष्टिपुष्टिर्मतिधृतिः शान्तिस्वस्ति मती कान्तिर्नन्दिनी विघ्ननाशिनी तेजोवती त्रिनयना लोलाक्षी कामरूपिणी मालिनी हंसिनी माता मलयाचलवासिनी सुमुखी नलिनी सुब्रूः शोभना सुरनायिका कालकण्ठी कान्तिमती शोभिनी सूक्ष्मरूपिणी वज्रेश्वरी वामदेवी वयोवस्था विवर्जिता सिद्धेश्वरी सिद्धविद्या सिद्धमाता यशस्विनी विशुद्धिचक्रनिलया रक्तवर्णा त्रिलोचना खट्वाङ्गदी प्रहरणा वदनैकसमन्विता पायसानप्रिया त्वक्स्था पशुलोकभयङ्करी अमृताति महाशक्ति संवृता दाकिनीश्वरी अनहाताब्जनिलया श्यामा भावतनद्वया दंश्रोज्ज्वलाक्षमालादिधरा रुधिरसंस्थिता कालरात्र्यादिशक्तियोग वृता स्नुग्धौदनप्रिया महावीरेन्द्रवरदा राकिन्यम्बा स्वरूपिणी मणिपूराब्जनिलया वदनत्रयसंयुता वज्रातिकायिदोपेदा डामर्यादिभिरावृता रक्तवर्णामांश्चनिष्ठा गुडानप्रीतमानसा समस्तभक्तसुखदा लाकिन्यम्बा स्वरूपिणी स्वादिष्टानाम्बुजगता चतुर्वक्त्रमनोहरा शूलाद्यायुधसम्पन्ना पीतवर्णादिगर्विता मेधोनिष्ठा मधुप्रीता वन्दिन्यादिसमन्विता दद्यान्नासक्तहृदया काकिनीरूपधारिणी मूलाधाराम्बुजारूढा पञ्चवक्त्रासंस्थिता अङ्कुशादिप्रहरणा वरदादिनिषेविता मुद्गौतना सक्तचित्ता साकिन्यम्बा स्वरूपिणी आज्ञाचक्राब्जनिलया शुक्लवर्णा षडानना मज्जसंस्था हंसवती मुख्यशक्तिसमन्विता हरिद्रानैकरसिका हाकिनीरूपधारिणी सहस्रदलपद्मस्था सर्ववर्णोपशोभिता सर्वायुधधरा शुक्लसंस्थिता सर्वतोमुखी सर्वोदनप्रीतचित्ता याकिन्यम्बा स्वरूपिणी स्वाहा स्वता मतिर्मेधा श्रुति स्मृतिरनुत्तमा पुण्यकीर्ति पुण्यलभ्या पुण्यश्रवणकीर्तना पुलोमजाचिता भन्तमोचनी भर्परालका विमर्शरूपिणी विद्या वियधादि जगत्प्रसूः सर्वव्याधि प्रशमनी सर्वमृत्युनिवारिणी अग्रगण्या चिन्त्यरूपा कलिकल्मषनाशिनी कात्यायनी कालहन्त्री कमलाक्षनिषेविता ताम्बूलपूरितमुखी धारिणी कुसुमप्रभा मृगाक्षी मोहिनी मुख्या मृडानी मित्ररूपिणी नित्यतृप्ता भक्तनिधि नियन्त्री निखिलेश्वरी मैत्र्यादि वासना लभ्या महाप्रलयसाक्षिणी पराशक्ति परानिष्ठा प्रज्ञान घनरूपिणी माध्वी भानालसा मत्था मातृका वर्णरूपिणी महाकैलास निलया मृणाल मृदुदौलथा महनीया दयामूर्तिर्महासाम्राज्यशालिनी आत्मविद्या महाविद्या श्रीविद्या कामसेविता श्रीषोडशाक्षरी विद्या त्रिकूटा कामकोटिका कडाक्ष किङ्खरी भूता कमला कोटिसेविता शिरस्थिता चन्द्रनिभा भालस्तेन्द्रधनुप्रभा। हृदयस्तारवी प्रख्या त्रिकोणान्तरदीपिका दाक्षायणी दैत्यहन्त्री दक्षयज्ञविनाशिनी। तरोन्दोलितदीर्घाक्षी दरहाजोज्ज्वलन्मुखी कुरुमूर्तिर्गुणनिधिर्गोमादा गुहजन्मभूः। देवेशी दण्डनीतिस्था तरहाकासरूपिणी प्रतिबन्मुख्यरागान्धदिधिमण्डलपूजिता कलात्मिका कलानादा काव्यलाभविनोदिनी शशामररमावाणी स्वे दक्षिणसेविता आदिशक्तिरमेयात्मा परमा पावनाकृति अनेह कोटि ब्रह्माण्ड जननी दिव्यविग्रहा क्लिङ्कारी केवला गुह्या कैवल्यपततायिनी त्रिपुरा त्रिगजस्त्वन्त्या त्रिमूर्तिस्त्रिदशेश्वरी त्र्यक्षरी दिव्यगन्धाढ्या सिन्दूरतिलकाञ्चिता उमा शैलेन्द्रधनया गौरी गन्धर्वसेविता विश्वकर्पा स्वर्णगर्भा वरदा वागदीश्वरी ध्यानगम्या परिषेत्या ज्ञानदा ज्ञानविग्रहा सर्ववेदान्तसंवेद्या सत्यानन्दस्वरूपिणी लोपामुत्तार्चिता लीला क्लुप्त ब्रह्माण्डमण्डला अदृश्या दृश्यरहिता विज्ञात्री वेद्यवर्जिता योगिनी योगदा योग्या योगानन्द युगन्धरा इच्छाशक्ति ज्ञानशक्ति क्रियाशक्तिस्वरूपिणी सर्वाधारा सुप्रतिष्ठा सदसद्रूपधारिणी। अष्टमूर्तिरजाक्षेत्री लोकयात्राविदायिनी एकाकिनी भूमरूपा नित्वैदा द्वैतवर्जिता अन्नदा वसुधा वृद्धा ब्रह्मात्मैक्यस्वरूपिणी बृहती ब्राह्मणी ब्राह्मी ब्रह्मानन्दफलिप्रिया भाषरूपा बृहत्सेना भावभावविवर्जिता शुगरात्या शुभकरी शोभना सुलभा गतिः राजराजेश्वरी राज्यधायिनी राज्यवल्लभा राजत्कृपा राजपीडनिवेशितनिजाश्रिता राजलक्ष्मी कोशनादा सदुरङ्गफलेश्वरी साम्राजधायिनी सत्यसन्धा साहरमेकला दीक्षिता दैत्यसमनि सर्वलोकवशङ्करी सर्वार्थदात्री सावित्री सच्चिदानन्दरूपिणी देशकालपरिच्छिन्ना सर्वः सर्वमोहिनी सरस्वती शास्त्रमही गुगाम्बा गुव्यरूपिणी सर्वोपाधिविनिर्मुक्ता सदा शिवपतिप्रदा सम्प्रदायेश्वरी सात्विक कुरुमण्डलरूपिणी कुलोत्तीर्णाबहारात्या माया मधुमदीमहि गुणाम्बा गुव्यकारात्या कोमलाङ्गी कुरुप्रिया स्वतन्त्रा सर्वतन्त्रेसी दक्षिणामूर्तिरूपिणी सनकादिसमारात्या स्वज्ञानप्रदायिनी। चित्कलानन्दकलिका प्रेमरूपा प्रियङ्करी नामपारायण प्रीता नन्दिविद्या नटेश्वरी मिथ्या जगदधिष्ठाना मुक्तिता मुक्तिरूपिणी लाशप्रिया लयकरी लज्जा रम्भादिवन्दिता भावदा वसुधा वृष्टि पापारण्यदवानला दौर्भाग्यतूलवातूलजराद्वन्दारविप्रभा भाग्यबीचन्द्रिका भक्त चित्तकेकी गणागणा रोगपर्वतदम्बोलर्मृत्युदारुकुटारिका महेश्वरी महाकाली महाग्रासा महासना अपर्णा चण्डिका चण्डा मुण्डा सुरनिसूदिनी शराक्षरात्मिका सर्वलोकेशी विश्वधारिणी त्रिवर्गदा त्रिसुभगा त्रयम्बका त्रिगुणात्मिका स्वर्गापवर्गता शुद्ध जपा पुष्पनिभाकृतिः ओजोवती द्युधरा यज्ञरूपा प्रियव्रता दूराराट्या दुरादर्शा पाटालिकुसुमप्रिया महती मेरुनिलया मन्दारकुसुमप्रिया वीराराट्या विराडरूपा विरजा विश्वतोमुखी प्रत्यग्कृपा पराकासा प्राणदा प्राणरूपिणी मार्ताण्डभैरवाराट्या मन्त्रिनिन्यस्तराजदूः त्रिपुरेशी जयत्सेना निस्त्रैगुण्या परापरा सत्यज्ञानानन्दरूपा सामरस्य परायणा कपर्दिनी कलामाला कामदुःकामरूपिणी कलानिधि काव्यकला रसज्ञा रसशेवधिः पुष्टा पुराधना पूज्या पुष्करा पुष्करेक्षणा परञ्ज्योति परन्धामा परमाणु परात्परा। पाशहस्ता पाशहन्त्री परमन्त्रविभेदिनी। मूर्ता मूर्ता नित्यतृप्ता मुनिमानसहंसिका सत्यव्रता सत्यरूपा सर्वान्तर्यामिनी सती। ब्रह्मानि ब्रह्मजननी बहुरूपा बुधार्चिता रसवित्री प्रछन्दाज्ञा प्रतिष्ठा प्रकटाकृतिः प्राणेश्वरी प्राणदात्री पञ्चाशत्पीठरूपिणी विशृङ्खला विवित्कस्ता वीरमाता वियत्प्रसुः। मुकुन्दा मुक्तिनिलया मूलविग्रहरूपिणी भवज्ञा भावरोगग्नि भवचक्रप्रवर्तनी। छन्दसारा शास्त्रसारा मन्त्रसारा थलोदरी उदारकीर्ति उद्धामा वैभवावर्णरूपिणी। जन्म मृत्यु जरा तप्ता जनविश्रान्तिदायिनी सर्वोपनिषदुद्घुष्टा शान्त्यतीता कलात्मिका। गम्भीर गगनान्तस्था गर्विता गानलोलुपा कल्पनारहिता काष्ठा कान्ता कान्तार्थविग्रहा। कार्यकारणनिर्मुक्ता कामकेळीतरङ्गिता कनत्कनकताडङ्गा लीला विग्रहधारिणी अजाक्षय विनिर्मुक्ता मुग्धा क्षिप्रप्रसादिनी अन्तर्मुखः समाराध्या बहिर्मुखसुदुर्लभा त्रयी त्रिवर्गनिलया त्रिस्था त्रिपुरमालिनी निरामया निरालम्बा स्वात्मा रामा सुधाश्रुतिः संसारभङ्गनिर्मग्न समुद्धरण पण्डिता यज्ञप्रिया यज्ञकर्त्री यजमानस्वरूपिणी धर्माधाराधनाध्यक्षा धनधान्यविवर्धिनी विप्रप्रिया विप्ररूपा विश्वभ्रमणकारिणी विश्वग्रासा विद्रुमाभा वैष्णवी विष्णुरूपिणी अयोनिर्योनिनिलया कूटस्था कुलरूपिणी वीरगोष्ठिप्रिया वीरा नैष्कर्म्या नादरूपिणी विज्ञानकलना कल्या विदग्धा वैन्दवासना तद्वादिका तत्त्वमयी तत्त्वमत्तस्वरूपिणी सामगानप्रिया सौम्या सदा शिवकुटुम्बिनी सव्यापसव्यमार्गस्था सर्वाभद्विनिवारिणी स्वस्था स्वभावमधुरा धीरा धीरसमर्चिता चैतन्यार्घ्य समाराध्या चैतन्यकुसुमप्रिया सदोदिता सदा तुष्टा तरुणादित्यपाटला। दक्षिणा दक्षिणाराध्या धरस्मीरमुखाम्बुजा कौलिनी केवलानर्घ्या कैवल्यपदधायिनी स्तोत्रप्रिया स्तुतिमती स्तुतिः संस्तुतवैभवा मनस्विनी मानवती महेशी मङ्गलाकृतिः विश्वमाता जगद्धात्री विशालाक्षी विरागिनी प्रगल्भा परमोदारा परामोदा मनोमयी व्योमकेशी विमानस्था वज्रिणी वामकेश्वरी पञ्चयज्ञप्रिया पञ्चप्रेत मञ्चादिशायिनी पञ्चमी पञ्चभूतेशी पञ्चसङ्ख्योपचारिणी शाश्वती शाश्वतैश्वर्या शर्मधा शम्भुमोहिनी धराधरसुधा धन्या धर्मिणी धर्मवर्धिनी लोकातीता गुणातीता सर्वातीता शमात्मिका बन्धुककुसुमप्रख्या बाला लीला विनोदिनी सुमङ्गली सुखकरी सुवेशाढ्या सुवासिनी सुवासिन्यच्छनप्रीता शोभना शुद्धमानसा बिन्दुतर्पणसन्तुष्टा पूर्वजा त्रिपुराम्बिका दशमुद्रसमाराध्या त्रिपुरा शिवशङ्करी ज्ञानमुद्रा ज्ञानगम्या ज्ञानज्ञेयस्वरूपिणी योनिमुद्रा त्रिकण्ठेशी त्रिगुणाम्बा त्रिकोनघा अनघाद्भुतचारित्रा वाञ्छितार्थप्रदायिनी अभ्यासतिशयज्ञाता षडाध्वाधीतरूपिणी अव्याजकरुणामूर्तिरज्ञानध्वान्तदीपिका आभालगोपविदिता सर्वानुल्लघ्य शासना श्रीचक्रराजनिलया श्रीमत्त्रिपुरसुन्दरी श्रीशिवा शिवशक्त्यैक्यरूपिणी ललिताम्बिका। एवं श्रीललिता देव्या नाम्नां साहस्रकं जगुः इति श्रीब्रह्माण्डपुराणे श्रीललितासहस्रनामस्तोत्रं सम्पूर्णम्।